सम्यग्न्यायकलापेन महता भारतेन च उपबृंहितवेदाय नमो व्यासाय विष्णवे व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातन्तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। ब्रह्मसूत्राणाम् उच्चारण अनुच्चारण तत्र तृतीयाध्यायस्य द्वितीयः पादः संध्ये सृष्टिराहि संध्ये सृष्टिराहि संध्ये सृष्टिराहि संध्ये सृष्टिराहि निर्मातारं चैके निर्मातारं चैके निर्मातारं चैके निर्मातारं चैके निर्मातारं चैके पुत्रादयश्च निर्मातारं चैके पुत्रादयश्च निर्मातारं चैके पुत्रादयश्च निर्मातारं चैके पुत्रादयश्च संध्ये सृष्टिराहि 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 निर्मातारं चैके पुत्रादयश्च माया मात्रं तु माया मात्रं तु माया मात्रं तु माया मात्रं तु कार्त्स्न्येन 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 अनभिव्यक्तस्वरूपत्वात् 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 कार्त्स्न्येनानभिव्यक्त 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 कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् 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 निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्ये कार्त्स्न या इतना भी आना चाहिए कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् माया मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु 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 तिरोहितम् पराभिध्यानात्तु तिरोहितम् पराभिध्यानात्तु तिरोहितम् पराभिध्यानात्तु तिरोहितम् ततो यस्य ततो यस्य ततो यस्य ततो यस्य बन्धविपर्ययौ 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 बन्धविपर्ययौ
ततो ह्यस्य बंध विपर्ययौ ततो ह्यस्य बंध विपर्ययौ ततो ह्यस्य बंध विपर्ययौ ततो ह्यस्य बंध विपर्ययौ पराभिध्यानात्तु ततो ह्यस्य बंध विपर्ययौ पराभिध्यानात्तु तिरोहि ततो ह्यस्य पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययौ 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 पराभिध्यानात्तु तिरोहितं मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययौ मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् महाविद्यानात्तु तिरोहितं ततो यस्य बंध विपर्ययो मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराविद्यानात्तु तिरोहितं ततो यस्य बंध विपर्ययो मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिज्ञानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययो विपर्ययौ देहयोगाद्वासोपि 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 देह पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययौ देहयोगाद्वासोपि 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 संध्ये सृष्टिराहि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु तिर्कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययौ देहयोगाद्वासोपि संध्ये सृष्टिराहि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिज्ञानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययौ देहयोगाद्वासोपि संध्ये सृष्टिराहि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिज्ञानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययो देहयोगाद्वासोपि संध्ये सृष्टिराहि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिज्ञानात्तु तिरोहितं ततो ह्यस्य बंध विपर्ययो देहयोगाद्वासोपि सूचकश्च हि सूचकश्च हि सूचकश्च हि सूचकश्च हि सूचकश्च हि श्रुतेः सूचकश्च हि श्रुतेः सूचकश्च हि श्रुतेः सूचकश्च हि श्रुतेः आचक्षते च आचक्षते च आचक्षते च
आचक्षते च आचक्षते च तद्विदः आचक्षते च तद्विदः आचक्षते च तद्विदः आचक्षते च तद्विदः श्रुतेराचक्षते च तद्विदः श्रुतेराचक्षते च तद्विदः श्रुतेराचक्षते च तद्विदः श्रुतेराचक्षते च तद्विदः सूचकश्च हि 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 श्रुतेराचक्षते च तद्विदः देहयोगाद्वासोऽपि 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 सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तदभावो नाडीषु तदभावो नाडीषु तदभावो नाडीषु नाडीषु तच्छ्रुतेः नाडीषु तच्छ्रुतेः नाडीषु तच्छ्रुतेः नाडीषु तच्छ्रुतेः तच्छ्रुतेरात्मनि च तच्छ्रुतेरात्मनि च तच्छ्रुतेरात्मनि च तच्छ्रुतेरात्मनि च तदभावो नाडीषु तच्छ्रुतेरात्मनि च तदभावो नाडीषु तच्छ्रुतेरात्मनि च तदभावो नाडीषु तच्छ्रुतेरात्मनि च तदभावो तदभावो नाडीषु तच्छ्रुतेरात्मनि च आत्मनि च आत्मनि च तदभावो नाडीषु नाडीषु तदभावो नाडीषु तच्छ्रुतेरात्मनि च तदभावो नाडीषु तच्छ्रुतेरात्मनि च सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् अतः प्रबोधोऽस्मात् अतः प्रबोधोऽस्मात् अतः प्रबोधोऽस्मात् तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् तदभावो नाडीषु तच्छ्रुतेरात्मनि च आत्मनि च तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु स एव तु स एव तु स एव तु कर्मानुस्मृति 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 शब्दविधिभ्यः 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 अनुस्मृतिशब्दविधिभ्यः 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 स एव तु कर्मानुस्मृतिशब्दविधिभ्यः स एव तु कर्मानुस्मृतिशब्दविधिभ्यः स एव तु कर्मानुस्मृतिशब्दविधिभ्यः स एव तु कर्मानुस्मृतिशब्दविधिभ्यः।
अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः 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 मुग्धेऽर्थ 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 अर्धसम्पत्तिः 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 मुग्धेऽर्धसम्पत्तिः परिशेषात् मुग्धेऽर्धसम्पत्तिः परिशेषात् मुग्धेऽर्धसम्पत्तिः परिशेषात् मुग्धेऽर्धसम्पत्तिः परिशेषात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिः परिशेषात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिःपरिशेषात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिःपरिशेषात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिःपरिशेषात् सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिः परिशेषात् सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दबुद्धिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् सन्ध्ये सृष्टिराहहि निर्मातारञ्चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बन्धविपर्ययौ देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिः परिशेषात् सन्ध्ये सृष्टिराह हि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बन्धविपर्ययो देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्धसम्पत्तिः परिशेषात्
संथे सृष्टिराह हि निर्मातारं चैके पुत्रादयश्च माया मात्रं तु कार्ष्णेना व्यक्तस्वरूपत्वात् पराविद्यानात्तु तिरोहितं ततो यस्य बन्धविपर्ययो देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् सन्ध्ये सृष्टिराह हि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कार्ष्ण्येनानभिव्यक्तस्वरूपत्वात् पराविद्यानात्तु तिरोहितं ततो ह्यस्य बन्धविपर्ययो देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् नस्थानतोपि परस्य परस्योभयलिङ्गं सर्वत्र हि नस्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके नस्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके नस्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके नस्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके नस्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके प्रकाशवच्च अरूपवदेव हि तत्प्रधानत्वात् अरूपवदेव हि तत्प्रधानत्वात् अपि चैव मेके
अरूपवदेव हि तत्प्रधानत्वात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्च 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 अवैका अवैयथ्यात् प्रकाशवच्चावैयथ्यात् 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 अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् आह च तन्मात्रम् आह च तन्मात्रम् आह च तन्मात्रम् आह च तन्मात्रम् न स्थानतो विवरस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् आह च तन्मात्रम् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् आह च तन्मात्रम् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् आह च तन्मात्रम् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथात् आह च तन्मात्रम् दर्शयति चाथो दर्शयति चाथो दर्शयति चाथो दर्शयति चाथो अपि स्मर्यते अपि स्मर्यते अपि स्मर्यते अपि स्मर्यते दर्शयति चासो अपि स्मर्यते दर्शयति चाथो अपि स्मर्यते दर्शयति चाथो अपि स्मर्यते दर्शयति चाथो अपि स्मर्यते आह च तन्मात्रम् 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 दर्शयति चाथो अपि स्मर्यते अत एव चोपमा अत एव चोपमा अत एव चोपमा अत एव चोपमा अत एव च उपमा सूर्यकादिवत् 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 अत एव चोपमा सूर्यकादिवत् अत एव चोपमा सूर्यकादिवत् अत एव चोपमा सूर्यकादिवत् अत एव चोपमा सूर्यकादिवत् दर्शयति चाथो अपि स्मर्यते अत एव चोपमा सूर्यकादिवत् दर्शयति चाथो अपि स्मर्यते अत एव चोपमा सूर्यकादिवत्
दर्शयति चातु अपि स्मर्यते अत एव चोपमा सूर्यकादिवत् दर्शयति चातु अपि स्मर्यते अत एव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु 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 न तथा त्वम् अम्बुवदग्रहणात्तु न तथा त्वम् अम्बुवदग्रहणात्तु न तथा त्वम् अम्बुवदग्रहणात्तु न तथा त्वम् वृद्धिह्रास वृद्धिह्रासभाक्त्वम् अन्तर्भावात् उभयसामञ्जस्यात् उभयसामञ्जस्यादेवं दर्शनाच्च उभयसामञ्जस्यादेवं दर्शनाच्च वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च
प्रतिषेधति ततो ब्रवीति च भूयः प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः वृद्धिग्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः मन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः वृद्धिह्रासभाक्तमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः न स्थानतोऽपि सर्परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावय्यध्यात् आह च तन्मात्रं दर्शयति चाथोऽपि स्मर्यते अत एव चोपमा सूर्यकादिपत् अम्बुवलग्रहणात् न तथात्वं वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावय्यर्थात् आह च तन्मात्रं दर्शयति चाथोऽपि स्मर्यते अत एव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु न तथा त्वं वृद्धिह्रासभाक्त्वमन्तर्भयसामञ्जस्यादेवं दर्शनाच्च प्रभृतैव प्रतिषेधति ततो ब्रवीति च भूयः न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावय्यर्थात् आह च तन्मात्रं दर्शयति चाथोऽपि स्मर्यते अत एव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु न तथा त्वं वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावय्यर्थ्यात् आह च तन्मात्रं दर्शयति चाथोऽपि स्मर्यते अत एव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु न तथा त्वं वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च दर्शय
प्रभृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाहहि अपि संराधने प्रत्यक्षानुमानाभ्याम् अपि संराधने प्रत्यक्षानुमानाभ्याम् अपि संराधने प्रत्यक्षानुमानाभ्याम् अपि संराधने प्रत्यक्षानुमानाभ्याम् तदव्यक्तमाहहि अपि संराधने प्रत्यक्षानुमानाभ्याम् तदव्यक्तमाहहि अपि संराधने प्रत्यक्षानुमानाभ्याम् तदव्यक्तमाहहि अपि संराधने प्रत्यक्षानुमानाभ्याम् तदव्यक्तमाहहि अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाहहि
अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् प्रकृते तावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अभिसंराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् ततोऽनन्तेन तथा हि लिङ्गम् प्रकृते तावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अभिसंराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् ततोऽनन्तेन तथा हि लिङ्गम् प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीत च ब्रवीति च भूयः प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीत च भूयः तदव्यक्तमाह हि अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् उभयव्यपदेशात् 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 उभयव्यपदेशात्तु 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 अहिकुण्डलवत् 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 उभयव्यपदेशात्त्वहिकुण्डलवत् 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 प्रकाशाश्रयवद्वा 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 तेजस्त्वात् प्रकाशाश्रयवद्वा तेजस्त्वात् प्रकाशाश्रयवद्वा तेजस्त्वात् प्रकाशाश्रयवद्वा तेजस्त्वात् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा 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 प्रतिषेधाच्च पूर्ववद्वा प्रतिषेधाच्च पूर्ववद्वा प्रतिषेधाच्च पूर्ववद्वा प्रतिषेधाच्च परमतः सेतून्मान परमतः सेतून्मान परमतः सेतून्मान परमतस्येतून्मान सम्बन्धभेद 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 भेदव्यपदेशेभ्यः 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 उन्मानसम्बन्धभेदव्यपदेशेभ्यः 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 महाप्राण सर्वत्र परमतः सेतून्मानसम्ब
परमतस्सेतून् मानसम्बन्धभेदव्यपदेशेभ्यः परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः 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 पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् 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 पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु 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 बुद्ध्यर्थः पादवत् बुद्ध्यर्थः पादवत् बुद्ध्यर्थः पादवत् बुद्ध्यर्थः पादवत् सामान्यात्तु बुद्ध्यर्थः पादवत् सामान्यात्तु बुद्ध्यर्थः पादवत् सामान्यात्तु बुद्ध्यर्थः पादवत् सामान्यात्तु बोलिए सामान्यात्तु सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् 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 प्रकाशादिवत् स्थानविशेषात् प्रकाशादिवत् स्थानविशेषात् प्रकाशादिवत् स्थानविशेषात् प्रकाशादिवत् बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च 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 तथान्यप्रतिषेधात् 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 उपपत्तेश्च तथान्यप्रतिषेधात् उपपत्तेश्च तथान्यप्रतिषेधात् उपपत्तेश्च तथान्यप्रतिषेधात् उपपत्तेश्च तथान्यप्रतिषेधात् तथान्यप्रतिषेधा सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात्
प्रकाशाधिवत उपपत्तेश्च तथान्य प्रतिषेधात् सामान्यात्तु बोलिए सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशाधिवत् उपपत्तेश्च तथान्य प्रतिषेधात् सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशाधिवत् उपपत्तेश्च तथान्य प्रतिषेधात् सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशाधिवत् उपपत्तेश्च तथान्य प्रतिषेधात् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् मायामय मायामय मायामशब्दादिभ्यः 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 अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् अनेन सर्वगतत्वम् उपपत्तेश्च तथान्यप्रतिषेधात् उपपत्तेश्च तथान्यप्रतिषेधात् उपपत्तेश्च तथान्यप्रतिषेधात् सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् सर्वगतत्वम् आयामशब्दादिभ्यः अनेन सर्वगतत्वम् आयामशब्दादिभ्यः अनेन सर्वगतम् आयामशब्दादिभ्यः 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 सर्वगतत्वमायामशब्दादिभ्यः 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 तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः फलमत उपपत्तेः फलमत उपपत्तेः फलमत उपपत्तेः श्रुतत्वाच्च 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 फलमत उपपत्तेः श्रुतत्वाच्च फलमत उपपत्तेः श्रुतत्वाच्च फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव धर्मं जैमि निरत एव धर्मं जैमि निरत एव धर्मं जैमि निरत एव जैमिनिः अत एव श्रुतत्वाच्च धर्मं जैमि निरत एव श्रुतत्वाच्च धर्मं जैमि निरत एव श्रुतत्वाच्च धर्मं जैमि निरत एव श्रुतत्वाच्च
धर्मं जैमि निरत एव ऊर्वन्तु बादरायणः ऊर्वन्तु बादरायणः ऊर्वन्तु बादरायणः ऊर्वन्तु बादरायणः ऊर्वन्तु बादरायणो हेतुव्यपदेशात् ऊर्वन्तु बादरायणो हेतुव्यपदेशात् ऊर्वन्तु बादरायणो हेतुव्यपदेशात् ऊर्वन्तु बादरायणो हेतुव्यपदेशात् धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् श्रुतत्वाच्च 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 धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् अनेन सर्वगतत्वमायामशब्दादिभ्यः शब्दादिभ्यः भवप्रणयनम् फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत फलमत उपपद्यते उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः तत्फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् सामान्यात्तु बुद्ध्यर्थः पालवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात् सामान्यात् बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव ऊर्वन्तु बादरायणो हेतुव्यपदेशात्।
प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्च वैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्ते न तथा हि लिङ्गम् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि निरत एव पूर्वं तु बादरायणो हेतुव्यपदेशात् प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाहि अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्च वैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् उभयव्यपदेशात्त्वहि कुण्डलवत् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमिरत एव पूर्वं तु बादरायणो हेतुव्यपदेशात् प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाहि अपि संराधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्च वैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् उभयव्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमि श्रुतत्वाच्च धर्मं जैमि रत एव पूर्वं तु बादरायणो हेतुव्यपदेशात् सन्ध्ये सृष्टिराह हि निर्मातारञ्चैके पुत्रादयश्च मायामात्रं तु कार्त्स्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितं ततो ह्यस्य बन्धविपर्ययौ देहयोगाद्वा सोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दादिशब्दविधिभ्यः मुग्धेऽर्थसम्पत्तिः परिशेषात् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवद्वा वैयथ्यात् आह च सन्मात्रम्
दर्शयति चाथो अपि स्मर्यते। अतएव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु न तथा त्वं वृद्धि ह्रासभाक्तमन्तर्भावादुभयसामञ्जस्यादेवं दर्शनाच्च प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अपि संराधने प्रत्यक्षानुमानाभ्यां प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतो नं तेन तथा हि लिङ्गम् उभयं व्यपदेशात्त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मं जैमिनिरत एव पूर्वन्तु बादरायणो हेतुव्यपदेशात् इति तृतीयस्याध्यायस्य द्वितीयः पादः। सन्ध्ये सृष्टिराहे निर्मातारं चैके पुत्रादयश्च मायामार्दन्तुकार्ष्येणानभिव्यक्तस्वरूपत्वात् वराभिज्ञानात्तु तिरोहितं ततो ह्यस्य बन्धविपर्ययौ देहयोगाद्वासोऽपि सूचकस्य हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव कर्मानुस्मृतिशब्दविधिभ्यः मुग्धेऽर्थसम्बन्धिष्वनिशेषात् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि वेदादिति चेन्न प्रतिरेकमदद्वचनात् अपि चैवमेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयर्थ्यात् आह च तन्मात्रं दर्शयति चाथोऽपि स्मर्यते। अत एव चोपमा सूर्यकादिवत् अम्बुवदग्रहणात्तु न तथा त्वं वृद्धि ह्रासभाक्त्वमन्तर्व्यावालुभयसामञ्जस्यादेवं दर्शनात् प्रकृतैतावत्त्वं हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अपि सम्राधने प्रत्यक्षानुमानाभ्यां प्रकाशादिवच्चावैशेष्यं प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् उभयव्यपदेशात् त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्सेतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च प्रधान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमुपपत्तेः श्रुतत्वाच्च धर्मं चैनिरत एव पूर्वं तु बादरायणो हेतुव्यपदेशात् इति तृतीयस्याध्यायस्य द्वितीयः पादः। सन्ध्ये सृष्टिराहि निर्मातारं चैके पुत्रादयश्च मायामात्रं तु कात्स्न्येनानभिव्यक्तस्वरूपत्वात् मनाभिध्यानाप्लुतिरोहितं ततो यस्य बन्धविपर्ययौ देहयोगाद्वासोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतः प्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मूर्धेरसम्पत्तिपरिशेषात् न स्थानतोऽपि परस्योभयलिङ्गं सर्वत्र हि
भेदादि विजेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशवच्चावैयथ्यात् आह च तन्मात्रम् दर्शयति चाथो अपि स्मर्यते अत एव चोपमा सूर्यकाधिवत् अम्बुवदग्रहणात्तु न तथा त्वम् वृद्धिह्रासभाक्त्वमन्तर्भावादुभयसामञ्जस्यादेवम् दर्शनात् च प्रकृते तावत्त्वम् हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अपि सम्राधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यम् प्रकाशश्च कर्मण्यभ्यासात् अतोऽनन्तेन तथा हि लिङ्गम् उभयव्यपदेशात्त्वहि मुण्डनवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्येतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मम् चैमि निरत एव पूर्वम् कादरायणो हेतुव्यपदेशात् इति द्वितीयस्याध्यायस्य द्वितीयः पादः संस्कृते सृष्टिराह हि निर्मातारम् चैके पुत्रादयश्च मायामात्रम् तु कास्न्येनानभिव्यक्तस्वरूपत्वात् पराभिध्यानात्तु तिरोहितम् ततो यस्य बन्धविपर्ययो देहयोगाद्वा सोऽपि सूचकश्च हि श्रुतेराचक्षते च तद्विदः तदभावो नाडीषु तच्छ्रुतेरात्मनि च अतद्रबोधोऽस्मात् स एव तु कर्मानुस्मृतिशब्दविधिभ्यः मोक्षेऽर्थसम्पत्तिः परिशेषात् न स्थानतोऽपि परस्योभयलिङ्गम् सर्वत्र हि भेदादिति चेन्न प्रत्येकमतद्वचनात् अपि चैव मेके अरूपवदेव हि तत्प्रधानत्वात् प्रकाशश्चावैयथ्यात् आह च तन्मात्रम् दर्शयति चाथो अपि स्मर्यते अत एव चोपमा सूर्यकाधिवत् अम्बुवदग्रहणात्तु न तथा त्वम् वृद्धिरासभाक्त्वमन्तर्थावादुभयसामञ्जस्यादेवम् दर्शनाच्च प्रकृतैतावत्त्वम् हि प्रतिषेधति ततो ब्रवीति च भूयः तदव्यक्तमाह हि अपि सम्राधने प्रत्यक्षानुमानाभ्याम् प्रकाशादिवच्चावैशेष्यम् प्रकाशश्च कर्मण्यभ्यासात् ततोऽन्येन तथा हि लिङ्गम् उभयव्यपदेशाद्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च परमतस्येतून्मानसम्बन्धभेदव्यपदेशेभ्यः सामान्यात्तु बुद्ध्यर्थः पादवत् स्थानविशेषात् प्रकाशादिवत् उपपत्तेश्च तथान्यप्रतिषेधात् अनेन सर्वगतत्वमायामशब्दादिभ्यः फलमत उपपत्तेः श्रुतत्वाच्च धर्मम् चेमि निरत एव पूर्वम् तु पादरायणो हेतुव्यपदेशात् इति तृतीयस्याध्यायस्य द्वितीयः पादः।